ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య పాదార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం నమ్మకంలోని 3వ అనవాకం నేర్చుకోబోతున్నాం. నేర్చుకునే ముందు గణపతి ప్రార్థనతో మనం కార్యక్రమాన్ని ప్రారంభించుకుందాం. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः. हरिः ఓం. నేను ఒకసారి మంత్రం చెప్తాను, మీరు తిరిగి 2 సార్లు దాన్ని ఆ లైన్ రిపీట్ చేయండి. నమః సహమానాయ నిర్వ్యాధినే नमः सहमानाय निर्व्याधिने, नमः सहमानाय निर्व्याधिने, आव्याधिनीनां पतये आव्याधिनीनां पतये, आव्याधिनीनां पतये. नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये. नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये. नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये. नमो नमः ककुभाय निषङ्गिणे नमो नमः ककुभाय निषङ्गिणे, नमो नमः ककुभाय निषङ्गिणे. स्तेनानां पतये स्तेनानां पतये, स्तेनानां पतये. नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये. नमो नमः ककुभाय निषङ्गिणे, स्तेनानां पतये. नमो नमः ककुभाय निषङ्गिणे, स्तेनानां पतये. नमो नमो निषङ्गिण इषुधिमते नमो नमो निषङ्गिण इषुधिमते, नमो नमो निषङ्गिण इषुधिमते. तस्कराणां पतये तस्कराणां पतये, तस्कराणां पतये. नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये. नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये. नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये. नमो नमो वञ्चते परिवञ्चते नमो नमो वञ्चते परिवञ्चते, नमो नमो वञ्चते परिवञ्चते. स्थायूनां पतये स्थायूनां पतये, स्थायूनां पतये. नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये. नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये. नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये. नमो नमो निचेरवे परिचराय नमो नमो निचेरवे परिचराय, नमो नमो निचेरवे परिचराय. अरण्यानां पतये
अरण्यानां पतये अरण्यानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुं सद्भ्यः नमो नमः सृकाविभ्यो जिघागुं सद्भ्यः नमो नमः सृकाविभ्यो जिघागुं सद्भ्यः मुष्णतां पतये मुष्णतां पतये मुष्णतां पतये नमो नमः सृकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमः सृकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमः सृकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये प्रकृन्तानां पतये प्रकृन्तानां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय नमो नम उष्णीषिणे गिरिचराय नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये कुलुञ्चानां पतये कुलुञ्चानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यः नमो नम इषुमद्भ्यः नमो नम इषुमद्भ्यः धन्वाविभ्यश्च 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 नमो नम इषुमद्भ्यो धन्वाविभ्यश्च नमो नम इषुमद्भ्यो धन्वाविभ्यश्च नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः वो नमो नम आतन्वानेभ्यः वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च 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 वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यः वो नमो नम आयच्छद्भ्यः वो नमो नम आयच्छद्भ्यः विसृजद्भ्यश्च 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 वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च
वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यः वो नमो नमोऽस्यद्भ्यः वो नमो नमोऽस्यद्भ्यः विद्यद्भ्यश्च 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 वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः वो नमो नम आसीनेभ्यः वो नमो नम आसीनेभ्यः शयानेभ्यश्च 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 वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यः वो नमो नमः स्वपद्भ्यः वो नमो नमः स्वपद्भ्यः जाग्रद्भ्यश्च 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 वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यः वो नमो नमस्तिष्ठद्भ्यः वो नमो नमस्तिष्ठद्भ्यः धावद्भ्यश्च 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 वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः वो नमो नमः सभाभ्यः वो नमो नमः सभाभ्यः सभापतिभ्यश्च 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 वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यः वो नमो अश्वेभ्यः वो नमो अश्वेभ्यः अश्वपतिभ्यश्च वो नमः अश्वपतिभ्यश्च वो नमः अश्वपतिभ्यश्च वो नमः वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः वो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः वो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः నమకంలోని ఈ మూడవ అనువాకం పూర్తి చేసుకునే ముందు మనం దీన్ని మొదటి నుంచి ఒకసారి కలిపి చెప్పుకుందాం. వచ్చే భాగంలో మనం 4వ అనువాకాన్ని నేర్చుకుందాం. నమః సహమానాయ నివ్యాధిన ఆవ్యాధినీనాం పతయే నమో నమః కకుభాయ నిషంగిణే స్తేనానాం పతయే నమో నిషంగిణ ఇషుధిమతే తస్కరాణాం పతయే నమో వంచతే పరివంచతే స్థాయూనాం పతయే
नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्ृकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरि ओम तत्सत् श्री साईश्वरार्पणमस्तु ओम शान्ति शान्ति शान्तिः।